दशकं 19 पृतोस्तु नप्ता पृतुधर्मकर्मटः प्राचीनबर्हि युवतौ शतद्रुदौ प्रचेतसो नाम सुचेतसः सुतान् अजीजनन् त्वत्करुणाङ्गुरान् इव पितुः सिसृक्षा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिमम् एत्यतत्तटे सरोवरं सन्ददृशुर्मनोहरम् तदा भवत्तीर्थम् इदं समागतो भवो भवत्सेवकदर्शनाधृतः प्रकाशम् आसाद्य पुरप्रचेतसाम् उपादिशत् भक्ततवस्तवस्तवम् स्तवं जपन्दस्तममि जलान्तरे भवन्तमासे विशतायुतं समाह भवत्सुखास्वादरसात् अमीष्वियान् बभूव कालो ध्रुववन्न शीघ्रदा तपोभिरेषाम् अधिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवदात्मतां ययौ कृपाबलेनैव पुरप्रचेतसां प्रकाशमागपतकेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभि उदञ्जिदद्युतिः प्रचेतसां तावदयाचताम् अपि त्वमेव कारुण्यभराध्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुदिश्च कामदा अवाप्य कान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यतेति न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तां तनयाम् अवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथावितः त्वमीश वातालयनाथ पाहि माम्. ಶ್ರೀ ಗುರುವಾಯೂರಪ್ಪ ಶರಣಂ.